ॐ गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुनन्दे कुरु कुरुक्षेत्र गया गङ्गाप्रवासे पुष्करिणी एतानि पुण्यतीर्थानि देवस्नानकालं विष्णोर्विष्णुपुण्यानि आषाढकृष्णचतुर्दश्यां तथा भौमवासरे रोहिणी वृषभराशौ श्रीचन्द्रमासि सुस्थिते श्रीभास्करे मिथुने च छतारी शिवमन्दिरे प्रेमानन्दसन्तश्री कृपाश्रयस्थलीश्च वै कसकानन्दसन्तात्मा रूपेण शिवसेवया रव्यासारामराजिश्च नियालबारसिंहप्रियौ सर्वेश भक्तवृन्दस्य कल्याणाय इदमत्र वै गोळन्त्रा गौतमगोत्री कैलासलोचनात्मक दुर्गाप्रसादमासाद्य कनकेश्वरकृपया करिष्येऽहमभिषेक मारात्रिकं च तर्पणं कनकेशबुधेशाभ्यां छतारीश्वरतृप्तये मातृपितृकुलपितॄणामप्यस्तु हरिकृपा जगन्नाथो परं च श्री हरिहरात्मको प्रभु श्यामसुन्दररूपेण विश्वम्भरात्मको गुरु जय दासरथिभ्यं च नारायणोऽसौ वैष्णव ईशानाश्रीकराभ्यं च माधवांश्च पितर कृष्णकैलासवैदिश्च गोपीवासु पितृपिता विघ्नेश्वरो नरसिंहो श्रीराम भीमसेनदा दण्डपाणिश्च पित्रा वै महालक्ष्म्या अलक्ष्म्या सरस्वती नीलाराहास हेमदी कमलात्मा सुलोचना पितृकुलस्य पितृणा मस्तु वैकुण्ठवासति भारद्वाजीयगोत्रेण मातृकुलस्य च तथा राधाचरणवैदेही श्रीगणेशमतीश्वर वनमालिश्च मोक्तश्च वैद्यसुवर्ण्यतिप्रिया भरतकृष्णभीमिश्च जोना मधुत्रिलोचना सुना पद्मावती कुन्तु सा वासन्ती च चञ्चला जगन्नाथ सरस्वत्या ऋषिकेशसुरमया रजनीकान्तपितॄणां मद्दातृपितृरूपिणाम् आकीट ब्रह्मपर्यन्त मस्तु वैकुण्ठे वसति तेषामपत्यगणना मस्तु कल्याणं चिरम्। अथ श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डे अष्टमसर्ग। मन्थरात्वाभ्यसूयैनामुत्सृज्याभरणं च तत् उवाचेदं ततो वाक्यं कोपादुःखसमन्विता हर्षं किमर्थमस्थानि कृतवत्यसि बालिशि शोकसागरमध्यस्थं नात्मानमाबबुध्यसि मनसा प्रसहामि तं देवी दुःखार्दिता सती यशोचितव्ये हृष्टासि प्राप्य तं व्यसनं महत् शोचामि दुर्मति तं ते काहि प्रज्ञा प्रहर्षयेत्। अरे सपत्नीपुत्रस्य वृद्धिं मृत्योरिवागता भरतादेव रामस्य राज्यसाधारणाद्भयं तद्विचिन्त्य विषन्नास्मि भयं भीतादि जायते। लक्ष्मणो हि महाबहु रामं सर्वात्मना गत शत्रुघ्नश्चापि भरतं काकुत्स्थं लक्ष्मणो यथा प्रत्यासनक्रमेणापि भरतशिवभामिनी राज्यक्रमो विसृष्टस्तु तयोस्तावज्जवीयेषु विदुषाख्यत्र चारित्रे प्राज्ञास्य प्राप्तकारिणः भयात् प्रवेपे रामस्य चिन्तयन्ति तवात्मजं सुभगा किल कौसल्या यस्या पुत्रोऽभिषेक्ष्यति यौवराजेन महता स्वपुषेण द्विजोत्तमे प्राप्तं वसुमतीं प्रीतिं प्रतीतं हतविद्विषम् उपास्थास्यतिष्यसि कौसल्यां दासीवत्त्वं कृताञ्जलि एवं च तं सहास्माभिः तस्या प्रेष्या भविष्यसि पुत्रश्च तव रामश्च प्रेष्य तं हि गमिष्यति हृष्टा खलु भविष्यन्ति रामस्य परमा स्त्रियः अप्रहृष्टा भविष्यन्ति स्नुषास्ते भरतख्यै तां दृष्ट्वा परमप्रीतां ब्रुवन्तीं मन्थरां तत रामस्यैव गुणान् देवी कैकेयी प्रशंसः धर्मज्ञो गुणवान् दन्त कृतज्ञ सत्यवान् शुचि रामो राजसुतो ज्येष्ठो यौवराज्यमतो अर्हति भ्रातॄन् भृत्यां च दीर्घायु पितृवत् पालयिष्यति सन्तप्यसे कथं कुब्जे श्रुत्वा रामाभिषेचनं भरतश्चापि रामस्य ध्रुवं वर्षशतात् परं पितृपैतामहं राज्यं वाप्स्यति नरसर्भ सात्वमभ्युदये प्राप्ते दह्यमानेव मन्थरे भविष्यति च कल्याणे किमिदं परितप्यसे यथा वै भरतो मान्यस्तथा भूयोऽपि राघव कौसल्यातोऽतिरिक्तं च मम शुश्रूषते बहु राज्यं यदि हि रामस्य भरतस्यापि तदा मन्यते हि यथात्मानं यथा भ्रातॄन् राघवः कैकेय्या वचनं श्रुत्वा मन्थरा भृशदुःखिता दीर्घमुष्णं विनाश्वस्य कैकेयीमिदमब्रवीत् अनर्थदर्शिनिमूर्खात् नात्मानमवबुध्यसि शोकव्यासनविस्तीर्णे मज्जन्ति दुःखसागरे भविता राघवो राजा राघवस्य च यः सुत राजवंशात्तु भरत कैकेयी परिहास्यते न हि राज्ञः सुताः सर्वे राज्ये तिष्ठन्ति भामनि स्थाप्यमानेषु सर्वेषु सुमहानानयो भवेत् तस्माज्ज्येष्ठे हि कैकेयी राज्यतन्त्राणि पार्थिवा स्थापयन्त्यनवद्यङ्गी गुणवस्वीतरेष्वपि असावत्यन्तनिर्वहग्नस्तव पुत्रौ भविष्यति अनाथवसुखेभ्यश्च राजवंशाश्च वत्सले साहं त्वदर्थे सम्प्राप्ता त्वं तु मां नावबुध्यसि सा पत्नी वृद्धूयामि त्वं प्रदेयं जातुर्मर्हसि। ध्रुवं भरतं रामः प्राप्य राज्यमकण्टकं देशान्तरं नाययिता लोकान्तरमथापि वा। बाला एव हिमातुल्यं बाला एव नातुल्यं भरतो नायितस्त्वया। सन्निकर्षश्च सौहार्दं जायते स्थावरेष्विव भरतानुवशासोऽपि शत्रुघ्नस्तसमङ्गत लक्ष्मणो हि यथा रामं तथायं भरतं गत। श्रूयते हि द्रुमा कश्चित् सेतव्यो वनजीवनि सन्निकर्षादिशिखाभिरमोचितपरमाद्भयात्। गोप्ता हि सौमित्रिलक्ष्मणं चापि राघव अस्मिनोरिव सौभ्रात्रं तयोर्लोकेषु विश्रुतं। तस्मान्न लक्ष्मणे राम पापं किञ्चित् करिष्यति रामस्तु भरते पापं कुर्यादेव न संशय। तस्मा राजगृहादेव वनं गच्छतु राघव एतत् हि रोचते मह्यं भृशं चापि हितं तव। एवं ते ज्ञातिपक्षस्य श्रेयश्चैव भविष्यति यदि चेद्भरतो धर्मात् पितृं राज्यमवाप्स्यति। स ते सुखोचितो बालो रामस्य सहजरिपु संवृद्धार्थस्य नष्टार्था जीविष्यति कथं वसे। अभिद्रुतमिवारण्ये सिंहेन गजयूथपं प्रच्छाद्यमानं रामेण भरतं त्रातुमर्हसि। दर्पान्निराकृता पूर्वं त्वया सौभाग्यवत्तया रामगता सपत्नी ते कथं वैरं न यापयेत्। यदा च रामः पृथिवीमवाप्स्यते प्रभूतरत्नाकरशैलसंयुतां तदा गमिष्यस्य शुभं परां भवं सहैव दीना भरतेन भामिनी। यदा हि राम पृथिवीमवाप्स्यते ध्रुवं प्रणष्टो भरतो भविष्यति। अतो हि सञ्चिन्तस्य राज्यमात्मजे परस्य चैवास्य विवासकारणम्। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये श्रीमद् अयोध्याकाण्डे अष्टम सर्ग। चत्वारीश्वरसम्मुखे समागत्यात्र मङ्गले चाभिषेकसमयेद्य रामायणस्य पाठनं। रविवंशकुलश्रेष्ठो श्रीरामवनगमनं रविराहुग्रहग्रसी वासीन् मन्थराया गिरा रविनामात्रभक्तेन रविस्तेजो वदन्ति वा रविभानमिव भक्त्या अत्र मां पुनश्च रक्षितं। रघुदये यथा आशास्ति रामनामस्य वाचने राजा रामस्य यजासा मातृभक्त्यपि शिथिलान्। नियाळवारसिंहभक्तौ सर्वेशात्मारूपिणौ परं चत्वारीश्वरसेवायां सन्तसेवीश्वरूपिणौ सर्वदा मानसे धृत्वा सनातनस्य धर्मतः पालने सन्ति भक्ताश्च रामभक्तानुयायिनः। मुखे रामेति वदन्तः भक्ताश्च सुखिनश्चिरं तेषामस्तु परिवारे चिरसौख्यं च मङ्गलं। नमामीश्वरमहं चेश्वरांसिनं हनुमान् प्रभुं श्रीरामं च नमामिशं रामानुजं च लक्ष्मणं भरताग्रजमपि श्री शत्रुघ्नपूर्वजं तथा नमामि जानकीनाथं नर्मदा पावनीश्वरम्। हरि ओम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलावरणं तमालम् अङ्गे कृता किल विभूतिरपाङ्गलीला माङ्गल्यजासु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारे प्रेमात्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्मलेया सा मे श्रीं सुसागरसम्भवाया विश्वामरेन्द्रपदवी भ्रमदानदख्या। मानं दहेतुरधिकं मुरविद्विषोऽपि ईशा निषीदतु मयि क्षणमीक्षणार्ध बिन्देवरोदरसुहोदरमिन्दिराया आमीलिताख्यमधिगाम्य मुदा मुकुन्द। मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आख्येकरानकनीनिगपक्मनेत्रं भूतिर्भवेन्मम भुजङ्गशयङ्गनाया बाह्वन्तरे मधुरितसितकौस्तिभेजा हाराबलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाख्यमाला कल्याणमा वहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटवारे धाराधरे स्फुरति जादडिजङ्गनेव मातु समस्तजगतां महनीयमूर्ति निर्भद्राणि मे दिशुभार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्प्रभावान् मङ्गल्यवाजमजुमाति निमन्मदेन मज्जापदमन्थरमीक्षणार्धं मन्दालसञ्चमकरालयकन्यकाया दद्यादयानुपवनो द्रविणम्बुधारा मस्मिन् किञ्चन विहङ्गशिशो विशाने दुष्कर्मघर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनम्बुवाह इष्टाभिषेषमदयोऽपि जया जयार्ध दृष्ट्या ध्रुवे नवपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टान् पुष्टिं कृषिष्ट मम पुष्करविष्टराय गिरिजेवते त्रिगरुडधृतसुन्दरीति साकं भयसि शेखरवल्लभेति सृष्टिस्थितिप्रलकेलिसु संस्थितायि तस्यै नमस्त्रिभुवनेकगुरुस्तरुणि श्रुति नमस्वकर्मफलप्रसूति रति नमोऽस्तु रमणीयगुणार्णवायै शक्ते नमः शतपत्रनिकेतनाय पुष्टि नमस्तु पुरुषोत्तमवल्लभाय नमस्तु नालिकनिवाननाय नमस्तु जोगदूजन्मभूति नमस्तु सोमामृसुधराय नमस्तु नारायणवल्लभाय चम्पकनानि समृद्धर्मसरोराख्ये मामे मातृगुणमान्ये यत्कटिकर्मवासनविधिः सबकसन्मान्यशिष्टं सरसिजनसुरधवलतमानसभवते मनङ्गी त्रिभुवनपति गुरुमय दिग्धस्थिविकनकुममुखावसृष्ट स्ववयं प्रातर्नमामि जगतं जननीमशेष लोकाधिनाथ गुरुणिमुन् कमले कमलाख्य बलवेतं करुणापुरतं अवलोकमं किञ्चनानप्रतं पातं कृतं जय स्तुवन्ति जय स्तुतिब्रह्मविरण्वं त्रयिमे त्रयिमे त्रिगुणमद्रमां गुणैकवृद्रभाग्यभागिनो भवन्ति ते भुवि बुद्धभावितः सुवर्णधरसुतं इति सिंहसङ्ग्रहजकर्णधरसुमन श्रीलक्ष्मीशाय नमो नमः। ओम शंकर शंकरात्मने नमो नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु सगम तस्मै श्री गुरवे नमः। गुरुदेवाय नमो नमः। ओम गुरुदेवाय नमो नमः। ओम आदि शंकराचार्य नमो नमः। ओम श्री गुरुचरणाभ्यं नमो नमः। हरि ओम उग्रं वीरं महाळर्वातामकं नृसिंहं विषाणं भद्रं मृत्युर्मृत्यु नमाम्यहम्। ओम सप्तमुख्य नृसिंहेन सह सप्तमुख्य महालक्ष्मी नमस्ते। ओम महालक्ष्मी लक्ष्मीनृसिंहाभ्यं नमो नमः। ओम श्री लक्ष्मण सप्तमुखी लक्ष्मणसिंहाय विद्यं ओम लक्ष्मणसिंहाभ्यं नमो नमः। ओम श्री लक्ष्मणसिंहाभ्यं नमो नमः। हरि ओम। ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो माम गणनाथाय नमो नमः। ओम श्री गुरुचरण सरोज राज निज मन मुकुर सुधारी वरनो रघुवर विमल जगुणसरी ओम हनुमते नमो नमो हनुमते नमो हनुमते नमो। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव मृत्युर्मुख्यमामृतात्। ओम नमः नर्मदापदेश्वराय ओम नमः नर्मदापदेश्वराय ओम नमः नर्मदापदेश्वराय ओम नमः नर्मदा केदारेश्वराय ओम नमः नर्मदा विश्वेश्वराय ओम नमः नर्मदा सोमेश्वराय ओम नमः नर्मदा नागेश्वराय ओम नमः नर्मदा त्र्यंबकेश्वराय ओम नमः नर्मदा भीमशंकराय ओम नमः नर्मदा कृष्णेश्वराय ओम नमः नर्मदा ओंकारेश्वराय ओम नमः नर्मदा महाकालेश्वराय ओम नमः नर्मदा वैद्यनाथाय ओम नमः नर्मदा मल्लिकार्जुनाय ओम नमः नर्मदा रामेश्वराय नमः नर्मदा लिंगराजाय नमः नर्मदा लोकनाथाय नमः नर्मदा ईशानेश्वराय नमः नर्मदा संडेश्वराय नमः नर्मदा गोकर्णेश्वराय नमः नर्मदा ब्रह्मेश्वराय नमः नर्मदा कपिलेश्वराय नमः नर्मदा गुप्तेश्वराय। नमो नमो दक्षतारीश्वराय नमो नमो दक्षतारीश्वराय नमो नमो दक्षतारीश्वराय नमो नमः। ओम नमः नर्मदा गंगाधराय नमो नमः। ओम हर हर गंगे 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 हर हर गंगे। ओम नमो नर्मदा बुद्धेश्वराय नमो नर्मदा विश्वशांतिकरकाय नमो नमः। हरि ओम। उग्रं वीरं महाविष्णुं ज्वलं नर्मदामगं नृसिंहं जानभद्रमृतमृतनमाम्यं। ओम नृसिंहाय नमो नमो नृसिंहाय नमो नमो नृसिंहाय नमो नमः। ओम नमः भगवते वासुदेवाय बालाजी नारायण बालानारायण नमो नमः। ओम रंग रामाय नमो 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 रंग रामाय। ओम क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमः। क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमः। क्लीं कृष्णाय गोविंदाय गोपीजनवल्लभाय नमो नमः। ओम भूर्भुवः स्वः तस्य वर्ण भर्गो देवस्य धीमहि। ओम गायत्री देवी नमो नमः। ओम गंगे जमुने च गोदावरी सरस्वती नर्मदे सिन्धु जनेन्द्र गंगा कृष्ण एतानि पुण्यतीर्थानि देवस्नान गंगादि सप्तमातृका देवी नमो नमः। गंगादि सप्तमातृका देवी नमो नमः। हरि ओम। दुं दुर्गायै नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम दुं दुर्गायै नमो नमः। ओम कर्णधाराय नमो नमः। कर्णधाराय नमो कर्णधारायै नमो नमः। कर्णधाराय नमो नमः। कर्णधाराय नमो नमः। ओम पावकान सरस्वती वाजेवी वाजेवसु ओम सरस्वती नमो नमः। ओम या कुन्देन्दुतुषारहारधवळा या शुभ्रवस्त्रमृता या वीणा वरदन्नमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतसङ्गप्रभुति सदा वन्दे सा मां पातु सरस्वती भगवती निःशेषजाड्यं पां सरस्वती नमो नमः। ओम सर्वे ओम संताकारं ओम सिंह सीताय नमो सिंह सीताय रंग राधाय नमो रंग राधाय नमो नमः। ओम संताकारं भुजंगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शिवांगं लक्ष्मीकान्तं कमलनयनं ज्योतिर्विधानगम्यं वन्दे विष्णुं भवहरं सर्वलोकैकनाथं लक्ष्मीनारायणाभ्यां नमो नमः। ओम नीलाचलनिवासाय नित्याय परमात्मने बलभद्र जगन्नाथाय नमो नमः। ओम जगन्नाथाय नमो नमः। ओम जगन्नाथाय नमो नमः। ओम बद्रीविशालाय नमो नमः। बद्रीविशालाय नमो नमः। हरि ओम नमस्ते महामाय श्रीपीठेश्वर पूज्यते महालग्न नमस्ते गरुडारूढ़ कुलासुर भयंकरी सर्वपाप हरे देवी महालग्न नमस्ते कृष्ण गोविंद हरे मुरारे। हे नाथ नारायण वस हे नाथ नारायण वस हे नाथ नारायण वस। तमेव माता पिता तमेव तमेव बंधु सखा तमेव विद्या तमेव तमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्रं मा कश्चित् लक्ष्मण नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे पितृपुरुषमागत्य सुसो पुण्यवलेन वैकुण्ठं प्रति गच्छन्तं श्रीगुरुचरणाभ्यां नमो नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु सकल तस्मै श्री गुरवे नमो श्री गुरुचरणाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे। हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। त्वमेव माता पिता तमेव त्वमेव बन्धुः तमेव तमेव विद्याधर्मं तमेव सर्वं देवदेव। श्री गुरुचरणाभ्यां नमो नमः। श्री गुरुचरणाभ्यां नमो नमः। श्री हरिनारायण नमो नमः। श्री हरिनारायण नमस्ते गरुडारूढ़ कुलासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते। श्री कृष्ण गोविंद हरे मुरारे। हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। नमस्ते गरुडारूढ़ कुलासुर भयंकरी श्री गुरुचरणाभ्यां नमस्ते गरुडारूढ़ कुलासुर भयंकरी सर्व पाप महालक्ष्मी नमस्ते। श्री गुरुचरणाभ्यां नमो नमः। श्री कृष्ण गोविंद हरे मुरारे। हे नाथ नारायण नमो नमः। ओम त्र्यंबकं यजामि सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव मृत्युर्मुक्षीयमां नमो नर्मदा बुद्धेश्वराय नमो नवरत्नचत्वारीश्वराय नमो नवरत्नचत्वारीश्वराय नमो नमः। श्री गुरुचरणाभ्यां नमो नमस्ते गरुडारूढ़े कोलासुर भयंकरी सर्वपापर महालक्ष्मी नमस्ते गरुडारूढ़े। श्री गुरुचरण नमस्ते गरुडारूढ़े। श्री हरिनारायण नमो नमः।